वक्रतुण्डमहाकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे स्वतः सिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिपटं सदा सद्वीचीवीजटिभिरवदाता त्रिभुवनम् अनन्तैः प्रयतैः अनन्तहेशाहरणम् अताशेषावद्यं राजसंज्ञाकाचिदन्तर्निसायाः प्रज्ञादृष्टेरञ्जनश्री अपूर्वा वक्त्रीवेदान् वासुमे वाजिवक्त्रा वागीसाख्यवासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्रारणबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये अपौरुषेरपि वाक्प्रपञ्चैः अव्यापिके भूतिमदुष्टपारां स्तुवन्नहं मुग्धतिथि त्वयैव कारुण्यो नाम कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः सुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन्निहितं विरिञ्चो वाचामिदे वञ्चितभागधेयः दैत्यापनीतान् दयेव भूयोऽपि अद्यापयिष्यो निगमानते त्वं वितर्कडोलां जवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देवसिदसेश्वराणाम् अस्पृश्यलोलायितमाद्याज्यं भगवं सप्ताचिसप्ततन्तोः आकस्तिवान् मन्त्रमयं शरीरम् अखण्डसारे हविषां प्रदानैः अप्यायनं व्योमसदां विधत्से यन्मूलैर्प्रतिभाजितत्वं या मूलात्माय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः तामक्षरामक्षरमातृकान्ते अव्याकृताव्याकृतवासित्वं नामानि रूपाणि च यानि पूर्वं संसारे तेषां चरमां प्रतिष्ठां भागीश्वरत्वां तदुपज्ञवाचः मुग्धेन्दुनिश्यन्तविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वीरामुदारां वदुन्दसिन्धोः मनोगतं पश्यति यदात्मा मनीषिणां मानसराजहंसं स्वयं पुरोभावविवादभाजः तिरुकुर्वते तस्यो विरोयतारणम् अभीक्षणार्थं कलयन्ति ये त्वाम् आप्लावयन्तां वसुधैर्मयूखैः वाचां प्रवाहेरनिवारितैस्ते मन्दयुतां क्षमन्ते स्वामिन् भवद्ध्यानसुधाक्षेकात् महन्मदन्या पुलकानुबन्धम् अर्चिते क्वापि निरूढमूलम् अये शिवानन्दम् अनुकुरन्तं स्वामिन् प्रतीतहृदयेन धन्याः तज्ज्ञानचन्द्रोदयवर्तमानम् आनन्दपयोधिमन्तः सर्वेक्षां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समुद्यवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति माया वैहारिणीं मोहनं पिञ्चिकान्ते निर्मितानां तपसां विपाका प्रत्येकश्रेयससम्पदो मे समेधि श्रीरसपादपद्मे संकल्पचिन्तामणय प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापगलालितानां तदङ्गराजीवरजकणानां भूयान्प्रसादमयिनाथ भूयात् परिस्फुरन्नुपुरचित्रभानु प्रकाशविद्रुततमोनिषण्णां परत्वयीं ते परिचिन्महेन्तः प्रबोधराजीवविभाससंज्ञां स्वच्छिन्तरालङ्करणोचितानां स्वयेव कल्पान्तरपालितानां मञ्जुप्रणादं मञ्जूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः संचिन्तयामि प्रतिभातास्तान् सन्दुक्षयन्तं समयप्रदीपान् विज्ञानकल्पध्रुवपल्लवाहं व्याख्यानमुद्रा मधुरं करन्ते चित्ते करोमि स्फुरिताक्षमालां सव्येकरं नादकरं मदीयं ज्ञानामृतोज्ज्वलालसानां लीलाघटीयन्त्रविभासितानां प्रबोधसिन्धूरन्वै प्रकाशैः प्रवालसन्दातमिवोद्वहन्तं विभावय देवतपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशुधैर्मयूखैः
सम्पीडयन्तं विष्णुश्चकोरान् विसामये त्वं नवपुण्डरीके जलद्धने चन्द्रमिव स्फुरन्तं सत्त्वमे देवा सदा कवीयाः दयातरङ्गान् सदा कटाक्षाः प्रेम पुंसाममृतान् चरन्ति सरस्वतीं संसितकामधेनुं विशेषवित्पार्षदेषु नाथा विरक्तगोष्ठी समराङ्गनेषु विजीषितो मयि कवितार्पितकेन्द्रान् जिह्वाग्रसिंहासनम् अभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुद्धृणन् शृङ्गमयेन धाम्ना स्वामिन् समाजेषु समे ऋषीयः स्वच्छन्दवादाः वभद्रशूराः नानाविधानाम् अगतिष्कलानाम् सावताराः परिग्रहाय नवं पात्रं